ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथ नवमोऽध्यायः। श्रीशुक उवाच, तेऽन्योन्यतोऽसुराः पात्रं हरन्तस्त्यक्तसौहृदाः, क्षिपन्तो दस्युधर्माणा आयान्तीं ददृशुः स्त्रियम्। अहो रूपमहो धाम, अहो अस्यानवं वयः। इति ते तामभिद्रुत्य पप्रच्छुर्जातहृच्छयाः। का त्वं कञ्जफलासाक्षी, कुतो वा किं चिकीर्षसि? कस्यासि वद वा मोरू, मथनन्तीव मनांसिनः। न वयं त्वामरैर्दैत्यैः सिद्धगन्धर्वचारणैः, नास्पृष्टपूर्वां जानीमो लोकेशैश्च कुतो नृभिः। नूनं त्वं विधिना शुभ्रूः प्रेषितासि शरीरिणां, सर्वेन्द्रियमनः प्रीतिं विधातुं सघृणेन किं? सा त्वं नः स्पर्धमानाना मेकवस्तुनिमानिनि, ज्ञातीनां बद्धवैराणां संविधत्स्वसुमध्यमे। वयं कश्यपदायादा भ्रातरः कृतपौरुषाः, विभजस्व यथा न्यायं नैव भेदो यथा भवेत्। इत्युपामन्त्रितो दैत्यैर् मायायोषिद्वपुर्हरिः, प्रहस्य रुचिरापाङ्गैर्निरीक्षन्निदमब्रवीत्। श्रीभगवानुवाच, कथं कश्यपदायादाः पुंश्चल्यां मयि सङ्गताः? विश्वासं पण्डितो जातु कामिनीषु न यातिः, शालाभृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विषः। सख्यान्याहुरनित्यानि नूतनं नूतनं विचिन्वताम्। श्रीशुक उवाच, इति ते क्ष्वेलितैस्तस्य आश्वस्तमनसोऽसुराः, जहसुर्भावगम्भीरं ददुश्चामृतभाजनम्। ततो गृहीत्वामृतभाजनं हरिर्बभास ईषत्स्मितशोभया गिरा, यद्यभ्युपेतं क्वच साध्वसाधु वा, कृतं मया वो विभजे सुधामि माम्। इत्यभिव्याहृतं तस्य आकर्ण्यासुरपुङ्गवाः, अप्रमाणविदस्तस्यास्तत्तथेत्यन्वमंसत। अथोपोष्य कृतस्नाना हुत्वा च हविषानलम्, दत्त्वा गोभिप्रभूतेभ्यः कृतस्वस्त्ययनाद्विजैः। यथोपजोषं वासांसि परिधाया हतानि ते, कुशेषु प्राभिशन् सर्वे प्रागग्रेष्वभिभूषिताः, प्राग्मुखेषूपविष्टेषु सुरेषु दितिजेषु च, धूपामोदितशालायां जुष्टायां माल्यदीपकैः। तस्यां नरेन्द्रकरभोरुरुषदुकूलश्रोणीतटालसगतिर्मदविह्वलाक्षी, सा कूजति कनकनूपुरसिञ्जितेन
कुम्भास्तनी कलश पाणिरथा विवेश ताम श्री सखीं कनक कुंडल चारु कर्ण नासा कपोल वदनाम पर देवताख्याम संवीक्ष सम्मुहुरुस्मित वीक्षणेन देवासुरा विगलितस्तनपाटिकान्ताम् असुराणां सुधादानं सर्पाणामिव दुर्नयं मत्वा जातिनिशंसानां नतां व्यभजदच्युतः कल्पयित्वा पृथक् पंक्ति रुभयेषां जगत्पतिः तांश्चोपवेशयामास स्वेषु स्वेषु च पंक्तिषु दैत्यान् गृहीत कलशो वञ्चयन्नुपसञ्चरैः दूरस्थान् पाययामास जरा मृत्युहरां सुधां ते पालयन्तः समय मसुराः स्वकृतं नृप तूष्णीमासन् कृतस्नेहाः स्त्रीविवादजुगुप्सया तस्यां कृतातिप्रणयाः प्रणयापायकातराः बहुमानेन चाबद्धा नोचुः किञ्चन विप्रियं देवलिङ्गप्रतिच्छन्नः स्वरभानुर्देवसंसदि प्रविष्टः सोममपिबत् चन्द्रार्काभ्यां च सूचितः चक्रेण अक्षुरधारेण जहारपिबतः शिरः हरिस्तस्य कबन्धस्तु सुधया प्लावितोपतत् शिरस्त्वमरतां नीत मजो ग्रहमचीक्लृपत् यस्तु पर्वणि चन्द्रार्का वभिधावति वैरधीः पीतप्राये मृते देवैर्भगवान् लोकभावनः पश्यतामसुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणाः समदेशकाल हेत्वर्थकर्ममतयोऽपि फले विकल्पाः तत्रामृतं सुरगणाः फलमञ्जसापुर्यत्पादपङ्कजरजः श्रयणान्न दैत्याः यद्युज्यते सुवसुकर्ममनोवचोभिर्देहात्मजादिषु नृभिस्तदसत्पृथक्त्वात् तैरेव सद्भवति यत् क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने नवमोऽध्यायः श्रीकृष्णार्पणमस्तु।